वीतये वीतय अर्धगो सत्यमृतं वीतये वीतय अर्धगो सत्यगो सत्यमृतमृतगो सत्यं सत्यमिति सत्यम् ओषधयः प्रत्योषधय ओषधयः प्रतिगृह्णीत गृह्णीत प्रत्योषधय ओषधयः प्रतिगृह्णीत प्रतिगृह्णीत गृह्णीत प्रतिगृह्णीताग्निमग्निं गृह्णीत प्रतिगृह्णीताग्निं गृह्णीताग्निमग्निं गृह्णीत गृह्णीताग्निमेतमेतमग्निं गृह्णीत गृह्णीताग्निमेतम् अग्निमेतमेतमग्निमग्निमेतगो शिवमेतमग्निमग्निमेतगो शिवम् एतगो शिवमेतमेतगो शिवमायन्तमायन्तगो शिवमेतमेतगो शिवमायन्तम् शिवमायन्तमायन्तगो शिवमायन्तमभ्यायन्तगो शिवमायन्तमभि आयन्तमभ्यायन्तमायन्तमभ्यत्राभ्यायन्तमायन्तमभ्यत्र आयन्तमित्यायन्तम् अभ्यत्राभ्यभ्यत्र युष्मानत्राभ्यभ्यत्र युष्मान् अत्र युष्मानत्रात्र युष्मान् युष्मानिति युष्मान् यस्य नु विश्वा यस्य नु विश्वा अमतेरमतेर्विश्वा यस्य नु विश्वा अमतीः यस्यन्निति वि अस्यन् विश्वा अमतेरमतेर्विश्वा विश्वा अमतेररातेररातेरमतेर्विश्वा विश्वा अमतेररातेः अमतेररातेरमतेरमतेररातेर्निषेधन्नरातेरमतेरमतेररातेर्निषेधन्नो अरातेर्निषेधन्निषेधन्नरातेररातेर्निषेधन्नो नो निषेधन्नरातेररातेर्निषेधन्नः निषेधन्नो नो निषेधन्निषेधन्नो अपापनो निषेधन्निषेधन्नो अपा निषेधन्निति निषेधन्नो अपन अपापनो नो अपदुर्मतिं दुर्मतिमपनो नो अपदुर्मतिम् अपदुर्मतिं दुर्मतिमपापदुर्मतिगोहनद्धनद्दुर्मतिमपापदुर्मतिगोहनत् दुर्मतिगोहनद्धनद्दुर्मतिं दुर्मतिगोहनत् दुर्मतिमिति दुः मतिं हनदिति हनत् ओषधयः प्रत्योषधय ओषधयः प्रतिमोदध्वं मोदध्वं प्रत्योषधय ओषधयः प्रतिमोदध्वं प्रतिमोदध्वं मोदध्वं प्रतिमोदध्वमेनं मोदध्वं प्रतिमोदध्वमेनं मोदध्वमेनं मोदध्वमेनं पुष्पावतीरेनं मोदध्वमेनं पुष्पावतीः एनं पुष्पावतीरेनमेनं पुष्पावती सुपिप्पलाः पुष्पावतीरेनमेनं पुष्पावती सुपिप्पलाः पुष्पावती सुपिप्पलाः पुष्पावती सुपिप्पलाः पुष्पावतीरिति पुष्पावतीः सुपिप्पला इति सुपिप्पलाः अयं वो भोजमयं वो गर्भो भोजमयं वो गर्भः वो गर्भो वो गर्भ अर्त्विजो गर्भो वो गर्भ अर्त्विजः गर्भ अर्त्विजो गर्भो गर्भ अर्त्विजः रत्नमृत्विजो गर्भो गर्भ अर्त्विजः प्रत्नम् अर्त्विजः रत्नमृत्विजः प्रत्नगो सधस्थं रत्नमृत्विजः प्रत्नगो सधस्थम् प्रत्नगो सधस्थं रत्नगो सधस्थमाधस्थं रत्नगो सधस्थमा सधस्थगो सधस्थमा सददा सधस्थगो सधस्थमा सदत् सधस्थमिति सधस्थम् आसदद सददा सदत्
असददित्यसदत् शतमानं भवति शतायुः पुरुषस्यतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्।